चिन्ता नास्ति। इदानीं सम्यक् अस्ति वा? now it is good. अश्वः धावति, अश्वः शीघ्रं धावति। कूर्मः गच्छति, कूर्मः मन्दं गच्छति। शीघ्रं मन्दं। उसेन बोल्ट धावति, उसेन बोल्ट शीघ्रं धावति। वृद्धः गच्छति, वृद्धः मन्दं गच्छति। अश्वः शीघ्रं धावति, अश्वः कथं धावति? अश्वः शीघ्रं धावति। अश्वः शीघ्रं धावति। कूर्मः मन्दं गच्छति, कूर्मः कथं गच्छति? मन्दं गच्छति। विमानं शीघ्रं गच्छति, विमानं कथं गच्छति? विमानं शीघ्रं गच्छति। लोकयानं मन्दं गच्छति, लोकयानं मन्दं गच्छति। लोकयानं कथं गच्छति? लोकयानं मन्दं गच्छति। सम्यक्, शीघ्रं मन्दं। सिंहः उच्चैः गर्जति, सिंहः उच्चैः गर्जति। कथं गर्जति? सिंहम् उच्चैः गर्जति। सिंहः कथं गर्जति? सिंहः उच्चं गर्जति। गर्जति। मार्जारः रोदिति, म्याऊ। मार्जारः कथं रोदति? मार्जारः मन्दं रोदति। शनैः रोदति। शनैः रोदति। पुनः उच्चैः शनैः। शीघ्रं मन्दं। उच्चैः शनैः। शीघ्रं मन्दं। सम्यक्। जनकः उच्चैः भाषणं करोति, जनकः भाषणं करोति। जननी शनैः भाषणं करोति, कथं भाषणं करोति? जनैः शनैः भाषणं करोति। उच्चैः शनैः। प्रश्नः कथं? श्रेया घोषाल मधुरं गायति, कथं गायति? मधुरं गावति। लता मधुरं गायति, गायति। जननी सम्यक् पचति, जननी कथं पचति? सम्यक् पचति। सम्यक्। पुत्रः सम्यक् पठति, पुत्रः कथं पठति? सम्यक् पठति। उत्तमम्। वातावरणं सम्यक् अस्ति, आरोग्यं सम्यक् अस्ति, उत्तमम्। प्रश्नः कथं? सम्यक्। एकमेकं वाक्यं वदामः। अरविन्दो महोदय, कथम् उपयुज्य प्रश्नः उत्तरम्। चालकः लोकयानं शीघ्रं चालयति। चालकः कथं लोकयानं चालयति? चालकः शीघ्रं लोकयानं चालयति। उत्तमं, सम्यक्। अनन्त महोदय। अश्व शीघ्रं धावति। अश्वः कथं धावति? अश्वः शीघ्रं धावति। सम्यक् भगिनि। श्रीरञ्जनी भगिनी, शीघ्रं वदामः। महिला कथं चलयति? महिला शीघ्रं चलयति। चलति। चालयति। चलति। सम्यक्। ईशा भगिनी।
जननी कथं पचति जननी सम्यक् पचति जयकुमार महोदय। द्विचक्रिका हम्म सम्यम चलति। द्विचक्रिका कथं चलति? द्विचक्रिका सम्यम चलति। सम्यक्। सम्यक् चलति। हम्म दानिका भगिनी, वैशाली भगिनी, दीपिका भगिनी, पूनम भगिनी, मुरारी गोपाल महोदय, वेंकट महोदय, ये हाँ वैशाली भगिनी बताइए। लता मधुरं गायति बालकः शीघ्रं चलति प्रश्नः लता मधुरं गायति प्रश्नवाक्यं लता कथं गायति हम्म तो लता मधुरं गायति सम्यक् दानिका बालक भगिनी। कथं चलति तो बालक शीघ्रं चलति हाँ उत्तमं दानिका भगिनी। पूनम भगिनी। बालकः कथं धावति बालकः शीघ्रं धावति उत्तमं मुरारी गोपाल दास महोदय। हाँ वेंकट महोदय। वृद्धः वृद्धः कथं गच्छति या वृद्धः कथं गच्छति वृद्धः मन्दः गच्छति मन्दं गच्छति सम्यक् दीपिका मन्दं भगिनी। गच्छति उत्तमं दीपिका भगिनी अस्ति वा अस्तु अग्रे गच्छामः। कथम् इदानीं परस्परं कथं भाषणं कुर्मः भवतः आरोग्यं कथमस्ति मम आरोग्यं सम्यक् अस्ति भवत्याः आरोग्यं कथमस्ति मम आरोग्यं सम्यक् अस्ति भवान् कथमस्ति अहं सम्यक् अस्मि भवती कथमस्ति अहं सम्यक् अस्मि दूरवाणी अस्ति भाषणं करोमि ईशा भगिनी अस्ति ईशा भगिनी चेन्नैनगरे अस्ति अहं मुम्बैनगरे अस्मि चिन्तयामः एवं तदा अहं पृच्छामि तत्र वातावरणं कथमस्ति वृष्टिः अस्ति वा शैत्यमस्ति वा उष्णता अस्ति वा वातावरणं कथमस्ति ईशा भगिनी वदति अत्र वातावरणं सम्यक् अस्ति वृष्टिः अस्ति उष्णता अस्ति चेत् वातावरणं सम्यक् नास्ति किमपि कथम् उपयुज्य परस्परं केवलम् एकं प्रश्नं पृच्छामः भवान् कथमस्ति भवती कथम् अस्ति ईशा भगिनी अनन्तरं भवती कथम् अस्ति अहं सम्यक् अस्मि भवतः पुत्र भवान् कथमस्ति अच्छा भवान् कथम् अस्ति अहं अहं सम्यक् अस्मि उत्तमं जयकुमार महोदय श्रीरञ्जिनी भगिनी भवत्य कथम् अस्ति भवती कथम् अस्ति भवती कथम् अस्ति अहं सम्यक् अस्मि भवत्या भवान् कथम् अस्ति अहं सम्यक् अस्ति अस्मि उत्तमं सम्यक् वैशाली भगिनी अरविन्द महोदय भवती कथम् अस्ति अहं सम्यक् अस्मि भवान् कथम् अस्ति अहं सम्यक् अस्मि उत्तमं पुत्रः कथं पठति पुत्रः सम्यक् पठति अभ्यासः कथं प्रचलति गृहे अभ्यासः कथं प्रचलति वा सम्यक् प्रचलति नो चेत् न भवति चिन्ता नास्ति कथं स्पष्टं कथम् अग्रे किमर्थं बालकः विद्यालयं गच्छति पठति बालकः पठनार्थं विद्यालयं गच्छति बालकः किमर्थं विद्यालयं गच्छति बालकः पठनार्थं विद्यालयं गच्छति सम्यक् जननी मन्दिरं गच्छति पूजां करोति जननी पूजार्थं मन्दिरं गच्छति
किमर्थं मन्दिरं जननी गच्छति? किमर्थं मन्दिरं जननी गच्छति? किमर्थं मन्दिरं गच्छति? जननी जननी पूजार्थं पूजार्थं मन्दिरं मन्दिरं गच्छति। गच्छति। सहोदरः आरोग्यार्थं योगासनं करोति। सहोदरः सहोदरार्थं योगासनं कथम् करोति। आरोग्यासनं करोति? सहोदरः करोति। सहोदरः अर्थं सहोदरः आरोग्यार्थं योगासनं करोति। योगासनं करोति। आरोग्यार्थं योगासनं योगासनं करोति। आरोग्यार्थं योगासनं करोति। योगासनं करोति। सम्यक्। जनकः मनोरञ्जनार्थं दूरदर्शनं पश्यति। जनकः किमर्थं दूरदर्शनं पश्यति? दर्शनं पश्यति? जनकः मनोरञ्जनार्थं दूरदर्शनं पश्यति। मनोरञ्जनं दूरदर्शनं पश्यति। मनोरञ्जनार्थं जननी आनन्दार्थं गायति। जननी किमर्थं गायति? जननी आनन्दार्थं गायति। जननी आनन्दार्थं गायति। प्रश्नः किमर्थं? किमर्थं न किमर्थं? किमर्थं? सहोदरः भोजनार्थम् उपाहारगृहं गच्छति। सहोदरः भोजनार्थम् उपहारगृहं गच्छति। नदी परोपकारार्थं वहति। नदी किमर्थं वहति? शिक्षकः समाजनिर्माणार्थं पाठयति। शिक्षकः किमर्थं पाठयति? शिक्षकः समाज निर्माणार्थं पाठयति। किमर्थं? प्रश्नः उत्तरं वदामः। किमर्थं? श्रीरञ्जनी भगिनी, भवती भवती आनन्दार्थं किं किं करोति? प्रश्नः उत्तरं। मम आनन्दार्थं भोजनं पश्यति। अहं पचामि किल? अहम् आनन्दार्थं पचामि। अहं किमर्थं पचामि? अहम् आनन्दार्थं पचामि। अहम् आनन्दार्थं पठामि। प्रश्नः किमर्थं अहं किमर्थं पठामि? अहं किमर्थं पठामि? अहम् आनन्दार्थं पठामि। सम्यक्। ईशा भगिनी, किमर्थम्? अहं संस्कृतं पठामि। अहं किमर्थं संस्कृतं पठामि? अहम् ज्ञानार्थं संस्कृतं पठामि। उत्तमं। पूनम भगिनी। अहं किमर्थं मन्दिरं गच्छामि? अहम् आनन्दार्थं मन्दिरं गच्छामि। उत्तमम्। अनन्त महोदय। अहं किमर्थं गीता पठामि? अहं सच्चित् आनन्दार्थं गीतां पठामि। उत्तमम्। अरविन्द महोदय। अहं किमर्थं दूरदर्शनं पश्यति? अहम् आनन्दार्थं दूरदर्शनं पश्यामि। सम्यक्। दानिका भगिनी। अहम् आनन्दार्थं पठति। अहं किमर्थं पठति? अहम् आनन्दार्थं पठामि। जयकुमार महोदय। पठामि। अहं किमर्थं योगा पठामि? अहम् आरोग्यार्थं योगा पठामि। योगासनं करोमि। योगं करोमि। उत्तमं। वैशाली भगिनी। अहं गायामि। अहं किमर्थं गायामि? अहं
आनंद अर्थम गायामि। आनन्दार्थं आन, आनन्दार्थम् आनन्द आनंद हाँ, आनंदार्थम गायामि। सम्यक् उत्तमं। श्रेयस महोदय अस्ति वा? यस् हा। बालकः किमर्थं क्रीडति? बालकः आनन्दार्थं क्रीडति। उत्तमम्। अन्य कोऽपि वक्तुम् इच्छति वा? वेङ्कट महोदय, मुरारी महोदय, दीपिका भगिनी। किमर्थं? भवान् किमर्थं संस्कृतं पठति? भवान् किमर्थं न पठति? भवान् किमर्थं क्रीडति? भवती किमर्थं पायसं पचति? एवं सर्वं किमर्थम्? अहं किमर्थं कार्यायानम् उत्तरम् अहम् आनन्दार्थं कार्यायामि। किम् आनन्दार्थं किं करोमि? आनन्दार्थं कार्यायामि। कार्यं करोमि। किम्? आनन्दार्थं कार्यं करोमि। अहम् आनन्दार्थं करोमि। सम्यक् उत्तमं। किमर्थं? किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थं? सप्तककाराः। किं, कुत्र, कति, कदा, कुतः, कथं, कुतः किमर्थं? कथं किमर्थं। सम्यक् स्पष्टम्। अग्रे गच्छामः। अद्य किञ्चित् नूतनं पठामः। भिक्षुकः अस्ति। जननी धनं ददाति। भिक्षुकः अस्ति। जननी धनं ददाति। जननी भिक्षुकस्य कृते धनं ददाति। जननी भिक्षुकस्य कृते धनं ददाति। पुत्रः अस्ति। जननी धनं ददाति। जननी पुत्रस्य कृते धनं ददाति। बालकः बालकस्य स्मरन्ति वा? बालकस्य नाम रामः। बालकः बालकस्य तत्र कृते योजयामः। भिक्षुकः भिक्षुकस्य कृते। पुत्रः अस्ति। जननी धनं ददाति। जननी पुत्रस्य कृते धनं ददाति। पुत्रः अस्ति। जननी भोजनं ददाति। जननी पुत्रस्य कृते भोजनं ददाति। जनकः अस्ति। जननी चायं पचति। जननी जनकः जनकस्य जनकस्य कृते चायं ददाति। उत्तमं। जनकस्य कृते। पितामहः अस्ति। पुत्रः उपनेत्रं ददाति। पुत्रः पितामहस्य कृते उपनेत्रं ददाति। पुत्रः पितामहस्य कृते उपनेत्रं ददाति। उत्तमं। पितामहः पितामहस्य कृते। जनकः जनकस्य कृते। अध्यापकः अध्यापकस्य कृते। गायकः गायकस्य कृते। केवलं गायकस्य न, गायकस्य कृते। गायकस्य कृते। बालकः बालकस्य कृते। पुत्रः पुत्रस्य कृते। चषकः चषकस्य कृते। हस्तः हस्तस्य कृते। चमसः चमसः कृते। स्यूतः स्यूतस्य कृते। सम्यक् उत्तमम्। अरविन्द महोदय बालकः बालकस्य कृते। ईशा भगिनी चषकः चषकस्य कृते। श्रेयस महोदय पुत्रः पुत्रकस्य कृते। बालकः बालकस्य कृते। स्यूतः स्यूतस्य कृते। पुत्रः पुत्रस्य कृते। श्रीरञ्जनी भगिनी सहोदरः सहोदरस्य कृते। जयकुमार महोदय ज्येष्ठः ज्येष्ठस्य कृते। अनंत महोदय अनुजः अनुजः
अनुजस्य कृते पुत्रः पुत्रः पुत्रस्य कृते सहोदरः सहोदरस्य कृते पुत्रः पुत्रस्य कृते स्यूतः स्यूतस्य कृते सम्यक् राघवेन्द्र महोदय गायकः गायकस्य कृते वैशाली भगिनी चमसः चमसः चमसस्य कृते पूनम भगिनी बालकः बालकः बालकस्य कृते सम्यक् बालकः बालकस्य कृते भिक्षुकः भिक्षुकस्य कृते बालिका अस्ति बालिका अस्ति जननी भोजनं ददाति जननी बालिकायाः कृते भोजनं ददाति समानमस्ति बालिका बालिकायाः नाम बालिकायाः कृते भोजनं ददाति महिला अस्ति जननी भोजनं ददाति जननी महिलायाः कृते भोजनं ददाति ददाति अध्यापिका अस्ति पुत्री पुस्तकं ददाति पुत्री अध्यापिकाः कृते पुत्री अध्यापिकाः कृते भोजनं ददाति अध्यापिकाः कृते बालिका बालिकायाः कृते अध्यापिका अध्यापिकायाः कृते अध्यापिकायाः पुत्री अध्यापिकायाः कृते पुस्तकं ददाति गायिका अस्ति बालिका पुष्पं ददाति बालिका बालिकायाः कृते पुष्पं ददाति उत्तमं गायिका गायिकायाः कृते गायिका गायिकायाः कृते महिला महिला महिलायाः कृते महिलायाः कृते बालिका बालिका बालिकायाः बालिकायाः कृते कृते उत्पीठिका उत्पीठिकायाः कृते मापिका मापिकायाः कृते पदद्वयं वदामः मापिका मापिका मापिकायाः कृते उत्पीठिका उत्पीठिकायाः कृते छुरिका छुरिकायाः कृते रमायाः कृते सीता सीतायाः कृते लता लतायाः कृते सम्यक् उत्तमं वैशाली भगिनी बालिका बालिकायाः कृते पदद्वयं बालिका बालिकायाः कृते पुनः भगिनी छात्रा छात्रा छात्रायाः कृते ईशा भगिनी अध्यापिका अध्यापिका अध्यापिकायाः कृते श्रेयस महोदय बालिका बालिका बालिकायाः कृते राघवेंद्र महोदय मापिका मापिकायाः कृते जयकुमार महोदय छुरिका छुरिका छुरिकायाः कृते श्रीरंजनी भगिनी स्थालिका स्थालिकायाः कृते अनंत महोदय गायिका गायिकायाः कृते अरविंद महोदय नायिका नायिकायाः कृते अस्तु बालिका बालिकायाः कृते बालकः बालकस्य कृते बालिका बालिकायाः कृते पुत्री अस्ति जननी भोजनं ददाति जननी पुत्र्याः कृते भोजनं ददाति पुत्री पुत्र्याः कृते सहोदरी अस्ति जननी भोजनं ददाति जननी सहोदर्याः कृते भोजनं ददाति नर्तकी अस्ति पुत्री पुष्पं ददाति पुष्पी पुत्री नर्तक्याः कृते पुष्पं ददाति पुत्री पुत्र्याः कृते सहोदरी
सहोदरी सहोदर्याः कृते सहोदर्याः कृते जननी जननी जनन्याः कृते जननी जनन्याः कृते लेखनी लेखनी लेखन्याः लेखनी लेखनीयाः कृते अंकनी अंकनी अंकन्याः कृते कूपी कृते कृते कूपी कूप्याः कृते भगिनी भगिनी भगिन्याः कृते सखी कन्याः सख्याः कृते पार्वती पार्वत्याः कृते पार्वत्याः कृते पार्वत्याः कृते देवकी देवत्याः कृते उत्तम बालकः बालकस्य कृते बालिका बालिकायाः कृते जननी जनन्याः जनन्याः कृते उत्तम जनन्याः कृते आनन्दमहोदय लेखनी लेखनी लेखन्याः कृते दानिका भगिनी अंकनी अंकनी अंकन्याः कृते वैशाली भगिनी कूपी कूपी कूप्याः कृते राघवेंद्र महोदय घटी घटियाः कृते श्रेयस महोदय नदी नदी नद्याः कृते पूनम भगिनी सहोदरी सहोदरी सहोदर्याः कृते ईशा भगिनी नर्तकी नर्तकी नर्तक्याः कृते रंजनी भगिनी जननी जननी जनन्याः कृते जयकुमार महोदय पुत्री पुत्र्याः कृते अरविंद महोदय पितामही पितामही पितामह्याः कृते उत्तमं बालकः बालकस्य कृते बालिका बालिकायाः कृते जननी जनन्याः कृते इदानीं चिन्तयन्तु गृहे पूजा अस्ति पूजा अस्ति जननी पश्यति पुष्पं नास्ति जननी वदति पुष्पम् आवश्यकं पुष्पम् आवश्यकं जनकः किं करोति जनकः आपणं गच्छति जनकः पुष्पस्य कृते आपणं गच्छति पुष्पम् आवश्यकं जनकः आपणं गच्छति जनकः पुष्पस्य कृते आपणं गच्छति पुष्पं पुष्पस्य कृते पुस्तकम् आवश्यकं सहोदरः पुस्तकालयं गच्छति सहोदरः पुस्तकस्य तस्य कृते पुस्तकालयं गच्छति पुस्तकालयं गच्छति मित्रम् अस्ति जननी भोजनं ददाति जननी मित्रस्य कृते भोजनं ददाति सम्यक् मित्रं मित्रस्य कृते फलं फलं फलस्य फलस्य कृते पुष्पं पुष्पं पुष्पस्य कृते पुस्तकं पुस्तकस्य कृते चित्रं चित्रस्य कृते चित्रस्य कृते गृहं गृहस्य कृते नगरं नगरस्य कृते मन्दिरं मन्दिरस्य कृते क्षीरं दुग्धं क्षीरं क्षीरं क्षीरस्य कृते मित्रं मित्रस्य कृते मित्रस्य कृते सम्यक् उत्तमं दानिका भगिनी पुस्तकं पुस्तकं पुस्तकस्य कृते वैशाली भगिनी फलं फलं फलस्य कृते फलं फलं न फलं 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 फलस्य कृते सम्यक् पूनम भगिनी पुष्पं पुष्पं पुष्पस्य कृते राघवेंद्र महोदय चित्रं चित्रं चित्रस्य कृते जयकुमार महोदय मित्रं मित्रस्य कृते श्रीरंजनी भगिनी नगरं नगरं नगरस्य कृते ईशा भगिनी
मन्दिरम्। मन्दिरं मन्दिरस्य कृते। अरविन्द महोदय गृहम्। गृहं गृहस्य कृते। अनन्त महोदय मित्रम्। मित्रं मित्रस्य कृते। सम्यक् स्पष्टं। बालकः बालकस्य कृते, बालिका बालिकायाः कृते, जननी जनन्याः कृते, पुस्तकं पुस्तकस्य पुस्तकस्य कृते। उत्तमम्। वाक्याभ्यासं कुर्मः। सः शिक्षकः अस्तु, प्रथमम् अभ्यासं कुर्मः। शिक्षकः शिक्षकः शिक्षकस्य कृते शिक्षकस्य कृते शिक्षकः भिक्षुकः भिक्षुकस्य कृते भिक्षुकस्य कृते। लता रमस्य रामस्य कृते बालिका रमायाः कृते। रम्याः कृते। रमायाः कृते लतायाः कृते। भगिनी भगिन्याः कृते। कृते सखियाः कृते। सख्याः कृते। सखी सख्याः कृते। उत्तमं। वाक्यं वदामः। सः शिक्षकस्य शिक्षकस्य कृते पुस्तकं ददाति। सः सः शिक्षकस्य भिक्षुकस्य कृते धनं ददाति। सः रमायाः कृते ददाति। भिक्षुकस्य आभरणं ददाति। धनं ददाति। लतायाः चित्रं ददाति। सः सम्यक् सम्यक्। एकवारम् अहं वदामि वाक्यानि। सः शिक्षकस्य कृते पुस्तकं ददाति। सः भिक्षुकस्य कृते धनं ददाति। सः रमायाः कृते आभरणं ददाति। सः लतायाः कृते फलं ददाति। सः भगिन्याः कृते चित्रं ददाति। सः सख्याः कृते शाटिकां ददाति। मित्रमस्ति, सः पुस्तकं ददाति। सः मित्रस्य कृते पुस्तकं ददाति। उत्तमम्। जननी भोजनं ददाति। पुत्रः जननी पुत्रकस्य कृते भोजनं ददाति। जननी पुत्रस्य कृते भोजनं ददाति। जनकः जननी जनकस्य कृते भोजनं ददाति। कृते भोजनं ददाति। बालकः बालकस्य कृते, जनकः जनकस्य कृते। जननी जनकस्य कृते भोजनं ददाति। पितामहः जननी भोजनं ददाति। मातामहः जननी मातामह्याः कृते भोजनं कृते। जनकः जनकस्य कृते, पितामहः पितामहस्य कृते, मातामहः मातामह्याः कृते। मातामही मातामह्याः कृते, मातामहस्य कृते। मातामह्याः कृते। मातामहः मातामहस्य कृते, पितामहः पितामहस्य कृते। कृते अपि योजयामः। मातामहः मातामहस्य कृते, पितामहः पितामहस्य कृते। उत्तमम्। सहोदरः अस्ति, जननी भोजनं ददाति। जननी जननी सहोदरस्य कृते भोजनं ददाति। पुत्रः अस्ति, जननी भोजनं ददाति। जननी पुत्रस्य कृते भोजनं ददाति। सम्यक्। मित्रम् अस्ति, जननी भोजनं ददाति।
जननी मित्रस्य कृते कृते भोजनं भोजनं ददाति। भोजनं ददाति बालिका अस्ति, जननी भोजनं ददाति। जननी बालिकायाः कृते भोजनं ददाति। कृते भोजनं ददाति। महिला अस्ति, जननी भोजनं ददाति। जननी महिलायाः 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 भोजनं ददाति। कृते भोजनं ददाति सम्यक्। पुत्री अस्ति, जननी भोजनं ददाति। जननी पुत्र्याः कृते भोजनं भोजनं ददाति। ददाति। कृते भोजनं ददाति। जननी जनन्याः कृते, पुत्री पुत्र्याः, पुत्र्याः कृते भोजनं ददाति। सहोदरी अस्ति, जननी भोजनं ददाति। जननी सहोदर्याः कृते भोजनं ददाति। पुत्र्याः हम्म, कृते भोजनं ददाति। सम्यक्, उत्तमम्। जनकः धनं ददाति। भिक्षुकः, जनकः जनकः भिक्षुकस्य कृते धनं ददाति। धनं ददाति। पुत्रः, जनकः जनकः पुत्रस्य कृते भोजनं ददाति। कृते धनं ददाति। सम्यक्। धनं सहोदरः, जनकः जनकः सहोदरस्य कृते धनं ददाति। सहोदर्याः कः वदति? बालकः बालकस्य कृते, सहोदरः सहोदरस्य कृते धनं सहोदरस्य ददाति। कृते। कृते बालकः अस्ति, जनकः धनं ददाति। जनकः बालकस्य कृते धनं ददाति। धनं ददाति। सम्यक्। बालिका अस्ति, जनकः जनकः बालिकायाः कृते धनं ददाति। धनं ददाति। जनकः बालिकायाः कृते धनं ददाति। अनुजा अस्ति, जनकः धनं ददाति। जनकः अनुजस्य कृते धनं ददाति। अनुजायाः जनकः अनुजायाः कृते धनं ददाति। माता जी, अनुज तो छोटा भाई होता है। अनुजः, अनुजा अनुजा लड़की। अनुजा, अनुजः बालकः, अनुजा बालिका। जनकः अनुजायाः कृते धनं ददाति। सम्यक्। सहोदरी अस्ति, जनकः धनं ददाति। जनकः कृते धनं ददाति। सम्यक्। पुत्री अस्ति, जनकः धनं ददाति। कृते धनं ददाति। उत्तमं, सम्यक्। ईशा भगिनी, जनकः नूतनवस्त्रम् आनयति। पुत्रः, जनकः पुत्रस्य कृते नूतनं वस्त्रम् आनयति। सम्यक्। पुत्री, जनकः पुत्र्याः कृते नूतनं वस्त्रम् आनयति। अग्रजा, जनकः अग्रजायाः कृते नूतनं वस्त्रं ददाति। मित्रं, जनकः मित्रस्य कृते नूतनं वस्त्रम् आनयति। उत्तमम्। अध्यापकः पुस्तकं ददाति। अरबिन्दो महोदय, अध्यापकः पुस्तकं ददाति। छात्रः, अध्यापकः छात्रस्य कृते पुस्तकं ददाति। छात्रा, अध्यापकः छात्रायाः कृते पुत्रं ददाति। पुस्तकं ददाति। पुस्तकं ददाति। सहोदरी, अध्यापकः सहोदर्याः कृते पुस्तकं ददाति। मित्रम्, अध्यापिकः मित्रस्य कृते पुस्तकं ददाति। सम्यक्। श्रीरञ्जनी भगिनी, जननी चायं पचति। पितामहः, जननी पितामहस्य कृते चायं पचति। महिला, जननी महिलायाः कृते चायं पचति। सहोदरी, जननी सहोदर्याः कृते चायं पश्यति। सम्यक्। पूनम भगिनी, पुष्पम् आवश्यकम्। जनकः आपणं गच्छति। जनकः पुष्पस्य कृते आपणः गच्छति। आपणं गच्छति। आपणं गच्छति।
जनकः आपणं गच्छति मापिका जनकः जनकः मापिकायाः कृते आपणः गच्छति आपणं गच्छति आपणं गच्छति स्यूतः जनकः जनकः स्यूतस्य कृते आपणं गच्छति लेखनी जनकः जनकः लेखन्याः कृते आपणं गच्छति उत्तमं सम्यक् श्रेयस महोदय वाक्यं वदामः वा जनकः बालकस्य नूतन वस्त्रम् आनयति बालकस्य कृते बालकस्य कृते नूतन वस्त्रम् आनयति सम्यक् जयकुमार महोदय जननी फलम् अस्य कृते आपणं पश्यति आपणं ददाति जननी फलस्य कृते आपणं गच्छति जननी फलस्य कृते आपणं गच्छति सम्यक् वैशाली भगिनी जननी पायसं पचति जननी जननी किमर्थं पायसं पचति वदतु वाक्यम् जननी बालकस्य कृते पायसं पचति अनुजा अग्रजस्य कृते फलं ददाति सम्यक् अन्य कोऽपि वक्तुमिच्छति वा बालकः बालकस्य कृते बालिका बालिकायाः कृते जननी जनन्याः कृते पुस्तकं पुस्तकस्य कृते पुस्तकम् आवश्यकं जनकः आपणं गच्छति जनकः पुस्तकस्य कृते आपणं गच्छति मापिका आवश्यकी पुत्रः आपणं गच्छति पुत्रः मापिकायाः कृते आपणं गच्छति लेखनी आवश्यकी पुत्रः आपणं गच्छति पुत्रः लेखन्याः कृते आपणं गच्छति चमसः आवश्यकः जनकः पाकशालां गच्छति जनकः चमसस्य कृते पाकशालां गच्छति आवश्यकः आवश्यकम् आवश्यकी चषकः आवश्यकः चमसः चमसः स्यूतः स्यूतः सम्यक् अन्यत् किं किम् आवश्यकं दण्डः दण्डः आवश्यकः पर्पटः पर्पटः आवश्यकः अवलेहः आवश्यकः अवलेहः आवश्यकः सूपः आवश्यकः आवश्यकः चाकलेहः चाकलेह आवश्यकः अपूपः आवश्यकः सम्पावः आवश्यकः पर्पटः आवश्यकः अवलेहः आवश्यकः सूपः आवश्यकः भोजनं आवश्यकः भोजनं आवश्यकम् भोजनं आवश्यकम् शाकं आवश्यकम् ओदनं आवश्यकम् अन्नं आवश्यकम् मधुरम् आवश्यकम् आवश्यकम् तक्रं
तक्रम तक्रम आवश्यकम् आवश्यकम् दधि आवश्यकम् दधि दधि आवश्यकः आवश्यकी आवश्यकम् आवश्यकी दधि आवश्यकम् दधि आवश्यकी दधि आवश्यकम् किमर्थम् अग्रे दधि वद आवश्यकम् दधि आवश्यकम् दधि आवश्यकम् सम्यक् उपसेचनम् उपसेचनम् सेचनम् आवश्यकम् आवश्यकम् क्वथितम् क्वथितम् आवश्यकम् आवश्यकम् पयोहितम् आवश्यकम् सत्यं किल पयोहिमम् आवश्यकम् उत्तमम् सुपिष्टकम् सुपिष्टकम् आवश्यकम् पुस्तकम् पुस्तकम् आवश्यकम् उत्तमम् मधुरगुलिका मधुरगुलिका आवश्यकम् आवश्यकम् आवश्यका आवश्यकी आवश्यकी रोटिका रोटिका आवश्यकी रोटिका आवश्यकी लेखनी लेखनी आवश्यकी लेखनी पत्रम् आवश्यकी पत्रम् पत्रम् आवश्यकम् पुष्पम् पुष्पम् आवश्यकम् जलम् आवश्यकम् भोजनं आवश्यकम् रोटिका आवश्यकी गुलिका आवश्यकी लेखनी लेखनी आवश्यकी औषधम् औषधम् आवश्यकम् अभ्यासः अभ्यासः आवश्यकः सम्यक् वाक्यं वदामः वा इतोपि शर्वाणीदास महोदय वाक्यं वदति वा भोजनम् आवश्यकम् भोजनम् आवश्यकं पुत्रः वदति भोजनम् आवश्यकं जननी भोजनं ददाति जननी भोजनं कस्य कृते ददाति भोजनं ददाति जननी जननी पुत्रः भोजनं ददाति जननी पुत्रस्य कृते पुत्रस्य भोजनं कृते सम्यक् जनकः अस्ति जननी भोजनं ददाति जननी जनकस्य कृते भोजनं ददाति सम्यक् जननी अस्ति पुत्री भोजनं ददाति पुत्री जनन्याः कृते भोजनं ददाति सम्यक् उत्तमम् भोजनं ददाति भोजनं परिवेशयति भोजनं पचति आनयति एवं सर्वं स्पष्टं वा एकं लघु सम्भाषणं पश्यामः किम् आवश्यकम् एतत् सर्वं पश्यामः पुत्रः अस्ति पितामही अस्ति पुत्रः आगच्छति वदति भोः पितामही बहु बुभुक्षा अस्ति भोजनम् आवश्यकं बुभुक्षा अस्ति भोजनम् आवश्यकम् पितामही वदति अस्तु अस्तु भोजनं परिवेशयामि हस्तं प्रक्षालयतु हस्तं प्रक्षालयतु आगच्छतु अहं भोजनं परिवेशयामि पितामही भोजनं परिवेशयति भोजने किं किम् अस्ति वदति वा भोजने किं किम् अस्ति रोटिका अस्ति ओदनम् अस्ति भोजने सूपः अस्ति भोजने शाकम् अस्ति दधि तक्रम् अस्ति
तक्रम तक्रम अस्ति भोजने रोटिका ओदनम् अन्नं समानम् ओदनम् अस्ति अन्नम् अस्ति सूपः अस्ति शाकम् अस्ति अवलेहः अस्ति खादति पुत्रः रोटिकां खादति पुत्रः अन्नं खादति पितामही वदति किम् आवश्यकम् रोटिका आवश्यकी वा अन्नम् आवश्यकं वा पुत्रः वदति आमाम् अन्नम् आवश्यकं रोटिका मास्तु अन्नम् आवश्यकम् पितामही अन्नं परिवेशयति पितामही अन्नं परिवेशयति अन्नं खादति शाकं खादति सूपं पिबति खादति पितामही पुनः पृच्छति किम् आवश्यकम् पुत्रः वदति पर्याप्तम् इतोपि मास्तु पर्याप्तम् भोजनं बहु स्वादिष्टम् धन्यवादः एवं लघु सम्भाषणम् यदा भोजनं कुर्मः गृहे तदा संस्कृतेन वक्तुं शक्नुमः वा किम् आवश्यकम् रोटिका आवश्यकी वा अन्नम् आवश्यकं वा सूपः आवश्यकः वा आमां किञ्चित् सूपं ददातु आमां किञ्चित् अन्नं ददातु आं रोटिका आवश्यकी एवं लघु लघु वाक्यं वक्तुं शक्नुमः लघुभाषणमस्ति अस्तु वाक्यं वदामः वा इतोपि इतोपि वाक्यम् अरविन्द महोदय जननी भोजनं परिवेशयति भोजनं परिवेशयति जननी रोटिका परिवेशयति जननी भोजनं परिवेशयति कस्य कस्य कृते भोजनं परिवेशयति जननी रोटिका अन्नं पुत्रस्य कृते जनकस्य कृते अच्छा ओके जननी जनकस्य कृते अन्नं परिवेशयति जननी पुत्रस्य कृते रोटिका परिवेशयति रोटिकां परिवेशयति जननी पुत्रस्य कृते सूपं परिवेशयति सम्यक् उत्तमम् ईशा भगिनी अध्यापकः पुस्तकं ददाति वदतु वाक्यानि वदतु माताजी कैन यू रिपीट सॉरी अध्यापकः पुस्तकं ददाति अध्यापकः बालकस्य कृते पुस्तकं ददाति अध्यापकः जनकस्य कृते पुस्तकं ददाति अध्यापकः बालिकायाः कृते पुस्तकं ददाति अध्यापकः छात्रायाः कृते पुस्तकं ददाति सम्यक् उत्तमं जयकुमार महोदय जनकः नूतनवस्त्रम् आनयति जनकः बालकस्य कृते नूतन वस्त्रम् आनयति जनक जननी अस्ति जनन्याः कृते नूतन वस्त्र आनयति जननी जनक ज्येष्ठ अस्ति ज्येष्ठ कृते नूतन वस्त्र आनयति जननी जनकः ज्येष्ठायाः कृते नूतनवस्त्रम् आनयति अग्रे जननी जनक बालकयाः कृते नूतन वस्त्र आनयति सम्यक् श्रीरञ्जनी भगिनी जनकः किमर्थम् आपणं गच्छति वदतु किम् आवश्यकं जनकः आपणं गच्छति जनकः फलस्य कृते आपणं गच्छति जनकः जनकः लेखन्याः कृते आपणं गच्छति जनकः अङ्कन्याः कृते
आपणं गच्छति जनकः फलस्य कृते आपणं गच्छति जनकः मापिकायाः कृते आपणं गच्छति उत्तमं श्रेयस महोदय जनकः धनं ददाति कस्य कस्य कृते धनं ददाति वदतु जनकः भोजनस्य कृते धनं ददाति सम्यक् जनकः जनकः कुप्यस्य कृते धनं कुप्याः कृते धनं ददामि जनकः सङ्गणक कृते सङ्गणकस्य कृते सम्यक् सङ्गणस्य कृते धनं ददामि जनकः दूरदर्शनस्य कृते धनं ददाति सम्यक् उत्तमम् अन्य कोऽपि वाक्यं वक्तुम् इच्छति वा पुत्रः पुत्रस्य कृते बालकः बालकस्य कृते पुस्तकं पुस्तकस्य कृते फलं फलस्य कृते बालिका बालिकायाः कृते मापिका मापिकायाः कृते जननी जननी जनन्याः कृते लेखनी लेखन्याः कृते सम्यक् अनीश पांडे महोदय वाक्यं वक्तुम् इच्छति वा Not today, Mataji. I left. चिन्ता नास्ति अस्तु शान्तिमन्त्रम् उक्त्वा समापयामः अनन्तरं भाषणं कुर्मः ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादः श्वः पुनर्मिलामः श्वः वर्गः अस्ति पुनर्मिलामः